नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितास्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्म उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरैरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तदा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेत् नित्यं न पीडा जायते क्वचित्। अष्टमस्थो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितास्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्म उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरैरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तदा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येकवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेत् नित्यं न पीडा जायते क्वचित्। अष्टमस्थो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं सौरेर्यनिर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितास्त्रकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्म उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरैरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। कवचं देवतावासं वज्रपञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तदा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येकवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठेत् नित्यं न पीडा जायते क्वचित्। अष्टमस्थो सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं सौरेर्यनिर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितास्त्रकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्म उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरैरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्गकं। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। कवचं देवतावासं वज्रपञ्जरसङ्गकं। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्दौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तदा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठेत् नित्यं न पीडा जायते क्वचित्। अष्टमस्थो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत्कवचं दिव्यं सौरेर्यनिर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति श्री ब्रह्माण्डपुराणे ब्रह्मनारद संवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्।